नमो नमः। सिद्धान्तकौमुद्याः तिङन्तप्रकरणे चतुर्विंशे पाठे भवतां समेषां सुहृदां स्वागतम् अस्ति। विगते पाठे भूधातोर् लुङि प्रथमपुरुषैकवचने अभूत् इति रूपं, प्रथमपुरुषद्विवचने च अभूताम् इति रूपं साधितम्। अद्य प्रथमपुरुषबहुवचने अभूवन् इति रूपं साधयितुम् अग्रे वक्ष्यते। तत्र सूत्रमस्ति सिजभ्यस्तविधिभ्यश्च। अस्मिन् सूत्रे पदद्वयं वर्तते। सिजभ्यस्तविधिभ्यः इति एकं, पंचमी बहुवचनान्तं च इति अव्ययम्। किंच अत्र नित्यं ङितः इति सूत्रात् ङितः इति पदम् अनुवर्तनीयम्, झेर्जुस् इति सूत्रं च अनुवर्तनीयम्। सिजभ्यस्तविधिभ्यः इत्यत्र इतरेतर योगो द्वन्द्वो वर्तते। सिच च अभ्यस्तश्च विधिश्च इति सिजभ्यस्तविधयः तेभ्यः सिजभ्यस्तविधिभ्यः। अतः सूत्रस्य अर्थो भविष्यति सिचः अभ्यस्तात् विदेश्च परस्य ङितः ङित संबंधिनः झेर् जुस् स्यात्। अनेन सूत्रेण किं क्रियते? झेः स्थाने जुस् आदेशो विधीयते। यथा झेर् जुस् इति सूत्रेण लिङः झेः स्थाने जुस् विधीयते, तथा अनेन सूत्रेण कस्य झेः जुस् विधीयते? ङित् संबंधिनः। ङितो ये लकाराः सन्ति तेषां स्थाने यः प्रथम पुरुष बहुवचने परस्मैपदे झिः आदेशो भवति, तस्य स्थाने जुस् विधीयते। कुत्र विधीयते? झेः स्थाने जुस् ङिति लकारेषु ङित्सु लकारेषु कुत्र केषु केषु धातुषु कदा कदा लुङ् लकारो विधीयते, तत्र पूर्व निमित्तम् उच्यते। यदा झिः सिचः परो भवति, सिचः परस्य अभ्यस्तात् परो भवति। यदा झिः अभ्यस्त संज्ञा वक्ष्यते, यस्य धातोः द्वित्वं विधीयते तस्य द्वयोः रूपयोः सम्मिलितयोः अभ्यस्त संज्ञा क्रियते उभे अभ्यस्तम इति सूत्रेण। अभ्यस्त संज्ञकात् धातोः परस्य झेः किंच विदः विदेः अर्थात् विद धातोः परस्य झेः स्थाने जुस् भवति। स झिः ङित् संबंधी चेत् स्यात्। एवं च सूत्रस्य अर्थः निर्गलितः सिचः अभ्यस्ताद् विदेश्च परस्य ङित् संबंधिनो झेर् जुस् स्यात्। सिचः परस्य अभ्यस्तात् परस्य विदेश्च परस्य यः ङित् लकार संबंधी झिः तस्य स्थाने जुस् भवति इति प्राप्ते। अनेन सूत्रेण अत्र साध्यमाने प्रयोगे भूधातोः लुङि लकारे प्रथम पुरुष बहुवचने साधयन्तु तावत् प्रयोगं भूधातोः भूतकालिक सत्ता क्रियावाचकात् लुङ् इति सूत्रेण लुङि लकारे
लुंग लंग द्रिंग छोटु धातः इति धातोः अडागमे लुंगः स्थाने प्रथम पुरुष बहुवचने झौ आदेशे अभू झी इति स्थिते झेः तिंग त्वात् सार्वधातुक संज्ञायां कर्तरि शप इति शपि प्राप्ते तम बाधित्वा चली लुंगी इति चलौ चलेः स्थाने चलेः सिच इति सिजादेशे अभू स झी इत्यत्र सिचः गातिस्था घूपा भूभ्यः सिचः परस्मैपदेषु इत्यनेन लुकी भूधातोः प्राप्तस्य गुणस्य झेः ङित्वात् किङिति च इत्यनेन निषेधे झेः स्थाने झोन्तः इति सूत्रेण अन्तादेशे प्राप्ते तम बाधित्वा सिजभ्यस्त विधिभ्यश्च इत्यनेन लुप्तः यः सिच तम प्रत्यय लक्षणेन निमित्तं कृत्वा तस्मात् परस्य सिचः परस्य ङित् संबंधिनः लुंग लकारः ङित् वर्तते तत्संबंधी तदादेशः अत्र झिः वर्तते तस्य झेः स्थाने जुस् आदेशः प्राप्तः तदेव लिखति ग्रंथकारः इति प्राप्ते सिजभ्यस्त विधिभ्यश्च इति सूत्रेण अभूझि इत्यत्र लुप्तं सिचम निमित्तीकृत्य झेः स्थाने जुसादेशः प्राप्तः अस्ति तर्हि भवति कथं न तत्र उच्यते आतः इति सूत्रं वर्तते नियमार्थम् इदं सूत्रम् अस्ति अस्य सूत्रस्य अर्थो भवति सिज लुकी आदन्तादेव झेर् जुस्यात् अतः सिज लुगन्तात् इति वक्तव्यम् इति वार्तिकम् अत्र पठितम् अस्ति तदनुसारम् अर्थो भवति सिज लुकी सति यत्र यस्य धातोः यस्मिन् प्रयोगे सिच लुप्तः अस्ति गातिस्था इत्यादिना सूत्रेण तत्र लुप्तं सिचम निमित्तीकृत्य यदि झेः स्थाने जुस् प्राप्तः अस्ति तर्हि स जुस् तत्रैव भवति कुत्र यत्र धातुः आकारान्तो वर्तते आतः नियमार्थम् इदं सूत्रम् अस्ति अन्यथा सिजभ्यस्त विधिभ्यश्च इत्यनेनैव जुसादेशः सिद्धः यथा अन्येभ्यः धातुभ्यो भविष्यति तथैव आदन्तादपि धातोः परः यः सिच् तस्मात् परस्य झेः जुस् भविष्यति इदं सूत्रं किमर्थम् अस्ति नियमार्थः अस्ति सिद्धे सति आरंभो नियमार्थो भवति पूर्व सूत्रेण जुसादेशे सिद्धे एव आरभ्यमाणो यह विधिः आतश्च इति स्वयं विधिः नियमार्थः अस्ति कः नियमः नियमः अस्ति सिज लुकि सति यदि झेः जुषादेशो भवति तर्हि आदन्तादेव धातोः परस्य झेः जुस् भवति नान्यस्मात् धातोः परस्य अन्यस्मात् आदन्त भिन्नात् धातोः परस्य सिचः स्थाने जुसादेश वारणार्थम् इदं नियम सूत्रं वर्तते यथा आदन्त भिन्नो धातुः भू धातुः तस्मात् परस्य सिचः लुकि सति झेः स्थाने जुस् आदेशो न भविष्यति अनेन नियमेन वारयिष्यते कुत्र भविष्यति यत्र धातुः आदन्तो वर्तते तत्रैव भविष्यति नान्यत्र
अत्र भूधातुः आदन्तो नास्ति अपितु ऊकारान्तो वर्तते। अतः सिचि लुकि सति प्रत्यय लक्षणेन अत्र झेह जुषादेशो न भविष्यति। अतः इति सूत्रेण जुषादेश निषेधे कृते झोन्तः इत्यनेन झेह अन्तादेशो भविष्यति। तर्हि किं रूपं भविष्यति? अभू अन्ति। अन्ति इति अजादिः वर्तते, अकारः आदिः अच वर्तते। तस्मिन् परे भू धातोः भुगागमो भविष्यति। भुभो भुग् लुङ् लिटोः लुङ् संबंधी अच वर्तते, अन्ते अकारः, तस्मिन् परे धातोः वुक् भविष्यति। आगमः स च कित्वात् अन्तावयवो भविष्यति। तर्हि रूपं भविष्यति अभूव अन्ति। सम्मेलने अभूवन्ति इकारस्य अन्त्यस्य इतश्च इत्यनेन लोपो भविष्यति। अन्त्यस्य तकारस्य संयोगान्तस्य लोपः इत्यनेन लोपो भविष्यति। लोपे कृते सति रूपम् अवशिष्टम् अभूवन् इति सिद्धम्। प्रथम पुरुष बहुवचने रूपम सिद्धम अभूवन्। एवं च प्रथम पुरुषे त्रिषु वचनेषु रूपाणि साधितानि एवमेव मध्यम पुरुषे अपि एक वचने अभूः इति रूपम यथा प्रथम पुरुषैक वचने अभूत तथा मध्यम पुरुषैक वचने अभूः सकारस्य ऋत्वो विसर्गः ऋत्वं विसर्गः सकारस्य ऋत्व विसर्गौ भवतः। द्विवचने थशः स्थाने तमादेशे अभूतम इति रूपम। बहुवचने थस्य स्थाने त इत्यादेशे अभूत इति रूपम। एवं उत्तम पुरुषैक वचने मिपि मिपः स्थाने अमादेशे अमः अकारः अच वर्तते, तस्मिन् परे भू धातोः भुगागमो भविष्यति। भुभो भुग् लुङ् लिटोः इत्यनेन भुगागमे कृते अभूव अम् सम्मेलने अभूवम् इति रूपं सेत्स्यति। द्विवचने वसः बहुवचने मसः सकारस्य लोपो भविष्यति नित्यङ्गितः। तर्हि रूपं सिद्धं भविष्यति अभूव अभूम इति। एवं लुङि सर्वाणि रूपाणि साधितानि अभूत अभूताम् अभूवन् अभूः अभूतम् अभूत अभूवम् अभूव अभूम इति। अग्रे अन्तिमः लिङ्लकारः अवशिष्टः वर्तते। तस्मात् पूर्वं माङि लुङ् इति यदुक्तं माङि प्रयुज्यमाने सति वाक्ये सर्वान् लकारान् बाधित्वा लुङ् लकार एव भवति। वर्तमानेपि भविष्यति अपि भूतेपि सर्वलकारान् बाधित्वा एक एव लकारो भवति लुङ् लकारः। एवं स्मोत्तरे लङ् च इत्यनेन स्मोत्तरे माङि प्रयुज्यमाने सति अन्यान् सर्वान् लकारान् बाधित्वा लुङ् लकारः पर्यायेन लङ् लकारश्च एतौ द्वौ लकारौ भवतः। एतयोः सूत्रयोः उदाहरणम् अपि उच्यते। तत्र विशेष कार्यं भवति किं न माङ् योगे इति सूत्रेण अडाटोः निषेधः। यदा माङः प्रयोगे स्मोत्तरस्य वा माङः प्रयोगे लुङ् लकारः लङ् लकारो वा आगच्छति तदा अडागमः धातोः न भवति। धातुः अजादिश्चेत् आडागमः प्राप्तः आडजादीनाम् इति सूत्रेण सोऽपि न भवति। तयोः अडाटोः
निषेधः क्रियते अनेन सूत्रेण न मांग योगे। मांग योगे न, मांग योगे किं न भवति? लुंग लंग लिंग छोटु धातः इति सूत्रात् अट इति अनुवृत्तम्, आठ जाति नाम इति सूत्रात् आठ इति अनुवृत्तम्। अतः एतौ अडाटौ आगमौ न भवतः इति सूत्रस्य अर्थो जायते। न मांग योगे अडाटौ नस्तः, तर्हि अड रहितम एव रूपम सिद्ध्यति। यथा मांगः प्रयोगम विना भू धातोः प्रथम पुरुषैक वचने रूपम भवति अभूत। तत्र यदि मांग योगे लुंग लकारः अस्ति तदा तत्र अडागमो न भविष्यति। तस्य न मांग योगे इति सूत्रेण निषेधो भविष्यति। अतः अडागमा भावे रूपम भविष्यति भूत। उदाहरणम् उच्यते मा भवान् भूत। अत्र मा शब्दस्य भूत शब्दस्य च उभयोः शब्दयोर्मध्ये भवान् इति शब्दः साभिप्रायं प्रयुक्तः। यतोहि यदि मध्ये भवान् इति शब्दः न प्रयुज्यते तर्हि अडागमे कृते अपि तदेव रूपं भविष्यति। मा अभूत सवर्ण दीर्घे मा भूत, अडागमा भावेपि तदेव रूपं भविष्यति मा भूत। तदा कथं ज्ञास्यते अस्माभिः यत् अत्र अडागमो विहितो न वा। अतः स्पष्ट रूप प्रतिपत्त्यर्थं द्वयोः शब्दयोः मध्ये भवान् इति शब्दः प्रयुक्तो वर्तते। मा भवान् भूत। इदानीं स्पष्टं भवति यत् भूत इत्यत्र अडागमो नास्ति। तथैव सर्वेषु पुरुषेषु सर्वेषु वचनेषु रूपं ज्ञेयम्। मा भवान् भूत इति प्रथम पुरुषैक वचने, द्विवचने मा भवन्तौ भूताम्, बहुवचने मा भवन्तो भूवन्। एवं मध्यम पुरुषे एक वचने मा त्वं भूः, द्विवचने मा युवां भूतम्, बहुवचने मा यूयं भूतः। एवं उत्तम पुरुषे एक वचने मा अहं भूवम्, द्विवचने मा आवां भूव, बहुवचने मा वयं भूम। एवमेव स्मोत्तरे लङ् च इति यदा स्मोत्तरे माङि लङ् प्रयुज्यते तदापि अडागमा भावे एवमेव रूपं ज्ञेयम्। मा भवान् भवत्, मा भवन्तौ भवताम्, मा भवन्तः भवन्, मा त्वं भवः। स्मोत्तरे प्रयोगे क्षम्यताम्, मा स्म भवान् भवत्। लङ् लकारस्तु तदैव भवति यदा स्मोत्तरः माङ् प्रयुज्यते। अन्यथा तु केवलं माङ् प्रयुज्यमाने लुङ् लकार एव भवति। लुङ् लकारस्य उदाहरणं तु पूर्वं प्रदत्तम्। इदानीं लङ् लकारस्य उदाहरणं वक्तव्यं। तत् स्मोत्तरे माङ् प्रयुक्ते सति भवति। मा स्म भवान् भवत्, मा स्म भवन्तौ भवताम्, मा स्म भवन्तः भवन्, मा स्म त्वं भवः, मा स्म युवां भवतम्, मा स्म यूयं भवत, मा स्म अहं भवम्, मा स्म आवां भवाव, मा स्म आवां भवामः। इत्येवं लङ् लकारस्य अटरहितानि रूपाणि भविष्यन्ति। न माङ् योगे इत्यस्य उदाहरणं दत्तम्। इदानीम् अन्तिमः लृङ् लकारो
विधेय लृंग लकारे रूपाणि वक्तव्यानि तत्र लृंग विधानार्थम सूत्रम वर्तते लिंग निमित्ते लृंग क्रियाति पत्तौ त्रीणि पदानि यत्र सूत्रे वर्तन्ते लिंग निमित्ते इति सप्तम्येक वचनान्तम लृंग इति प्रथमैक वचनान्तम क्रियाति पत्तौ इति सप्तम्येक वचनान्तम अनुवृत्तिरत्र एकः भविष्यति इति शब्दस्य वर्तते एक एव अन्ये तु अर्थाः सूत्रतः एव आयान्ति भविष्यति मर्यादा वचने वरेस्मिन् इति सूत्रात् भविष्यति इति पदम् अत्र अनुवृत्तं भवति अतः सूत्रस्य अर्थो निष्पद्यते हेतु हेतु मद भावादि लिंग निमित्तम इत्यस्य अर्थः लिंगः लकारस्य यन्निमित्तम यस्मिन् अर्थे लिंग लकारो विहितः एकस्तु अर्थः पूर्वम् उक्तः विधि निमंत्रणा मंत्रणाधिष्ट संप्रश्न प्रार्थनेषु लिंग विद्यादौ अर्थे विहितः लकारार्थ प्रक्रियायाम् अस्माभिः पठिष्यते अन्येषु अर्थेषु लिंग लकार विधायकानि अनेकानि सूत्राणि तत्र सन्ति तेषु सूत्रेषु सूत्रम् एकं वर्तते हेतु हेतु मतोर लिंग हेतु कारणम हेतुमत कार्यम तयोः हेतु हेतु मतोः अर्थात कार्य कारणयोः अर्थात कार्य कारण भावे हेतु हेतु मत भावे लिंग लकारो भवति तस्य लिंगः निमित्तं किं जातं हेतु हेतु मद भावः कार्य कारण भावः तस्मिन्नेव अर्थे अयं लिंग लकारोपि विधीयते कदा कस्मिन् काले भविष्यति अनुवृत्तम् अस्ति भविष्यति किंच पुनः कदा भवति लिंग लकारः तत्र उक्तं सूत्रे क्रियाति पत्तौ इत्यस्य अर्थः वृत्तौ कृतो वर्तते अतिपत्तिः नाम अनिष्पत्तिः असिद्धिः अतः क्रियायाः अनिष्पत्तौ गम्यमानायां सत्याम् भविष्यति काले लिंगः यन्निमित्तं हेतु हेतु मद भावादि तस्मिन् निमित्ते तस्मिन् अर्थे वाक्येन क्रियायाः असिद्धिः गम्यते चेत् तदा धातोः लिंग लकारो भवति लिंग लकार विधानार्थं त्रीणि निमित्तानि अपेक्षितानि एकः भविष्यत् कालः अपरः हेतु हेतु मद भावादिः तृतीयश्च क्रियायाः असिद्धिः एतेषु त्रिषु निमित्तेषु सत्सु धातोः लिंग लकारो भवति अयं सूत्रस्य अर्थः संजातः हेतु हेतु मद भावादि यत् लिंग निमित्तम् तत्र तस्मिन् हेतु हेतु मद भावादौ अर्थे भविष्यति अर्थे अनुवृत्त्या अयम् अर्थः संजातः भविष्यति काले लिंग स्यात् धातोः लिंग लकारो भवति
क्रियायाः अनिष्पत्तौ गम्यमानायाम् क्रियातिपत्तौ इति शब्दस्य अयम् अर्थः। क्रियायाः अतिपत्तिः, अतिपत्तिः अर्थात अनिष्पत्तिः असिद्धिः, क्रियायाः असिद्धौ गम्यमानायां सत्यां भवति लृङ्लकारः। हेतु हेतु मद भावे लिंग विहितः, हेतु हेतु मतोर लिंग सोपि भविष्यति एव भवति, तत्रापि अनुवृत्तिरस्ति भविष्यति इत्यस्य। यथा उदाहरणं तत्र वर्तते, कृष्णं नमेत् चेत् सुखं यायात्। कृष्ण कर्मकं नमनं हेतु वर्तते सुख प्राप्ते, कृष्ण नमनात् सुख प्राप्तिर्भवति। कृष्ण नमनम हेतु सुख प्राप्ति ही साध्यम कार्यम, तत्र लिंग भवति। तत्रैव यदि क्रियायाः असिद्धिः गम्यते तदा भविष्यति काले लिंग लकारो भवति अनेन सूत्रेण। ज्ञातम् अर्थः अवगतः, कश्चन संदेहो वर्तते नहीं, तर्हि प्रयोगः साधनीयः। लिंग लकारे भूधातोः प्रथम पुरुषैक वचने हेतु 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 मद भावे भविष्यति काले क्रियायाः असिद्धौ गम्यमानायां लिंग निमित्ते लिंग क्रियातिपत्तौ इति सूत्रेण लिंग लकारो विधीयते। लुंग लंग लिंग छोडुदात्तः इति अडागमो भवति। लिंगः स्थाने प्रथम पुरुषैक वचने तिप तिप आदेशो भवति, अनुबंध लोपे अभूति इति रूपम जातम्। तिपः सार्वधातुकत्वात् शप्राप्तः भवति, तम बाधित्वा स्यतासि लृलुटोः। तत्र लृ इति शब्देन उभयोः लृटश्च लृङ्गश्च ग्रहणं वर्तते इति व्याख्यातम् आसीत्। यथा लृटि लकारे भवति स्यः तथैव लृङि लकारे अपि स्यः प्रत्ययो भवति। स्यः प्रत्ययः तस्य स्यः प्रत्ययस्य आर्धधातुक संज्ञा भवति, आर्धधातुकं शेषः इत्यनेन। तस्य च इडागमो विधीयते आर्धधातुकस्य वलादेः इत्यनेन। वलादिः आर्धधातुकः स्यः तस्य इडागमो भवति, टित्वात् आदि भवति। तर्हि अ भू स्य ति भूशब्दस्य सार्वधातुकार्धधातुकयोः इति गुणः भवति। ओकारः अ भो इ स्य ति, ओकारस्य अवादेशः अभविष्यति, सकारस्य आदेश प्रत्यययो इति षत्वं मूर्धन्यादेशः। तेः इकारस्य इतश्च इति लोपः। एवं च रूपं सिद्धम् अभविष्यत्। अत्र इदं ध्येयं यत् भविष्यति काले लृटि लकारे यानि यानि कार्याणि भवन्ति तानि कार्याणि सर्वाणि अत्रापि भवन्ति। ततः विशेषः अत्र कः तदपेक्षया विशेषाणि कार्याणि सन्ति। एकम् अडागमः लुङ् लङ् दृङ् छोडुदात्तः इति, अपरम् इतश्च इति इकारलोपः, तिपः सिपः इकारलोपः। तस्थस्थमिपां तान् तन् तामः इत्यनेन तसः स्थाने तामादेशः, थसः स्थाने तमादेशः, थस्य स्थाने तादेशः, मिपः स्थाने अमादेशः। वसः मसः सकारस्य नित्यङ्गितः इत्यनेन लोपः इत्येतानि अधिकानि कार्याणि अत्र सन्ति। अन्यानि सर्वाणि कार्याणि लृड्वदेप भवन्ति। अतः लृट् लकार रूपाणां लृट् लकारे यानि रूपाणि तेषां रूपाणां ज्ञानानन्तरं येषु कार्येषु कृतेषु लृङः लकारस्य रूपाणि सुगमानि भवन्ति।
अतः लिङ्गः रूपाणि अस्माभिः वक्तुं शक्यन्ते। प्रथम पुरुषैकवचने अभविष्यात्, तथैव द्विवचने अभविष्यताम्, अत्र तसः तामादेशः। बहुवचने अभविष्यन्ति, अन्ते इकारस्य इतश्च इति लोपः, तकारस्य संयोगान्त लोपः, अभविष्यन्। मध्यम पुरुषैकवचने अभविष्यः, से इकारस्य इतश्च इति लोपः, सकारस्य ऋत्वं विसर्गः। द्विवचने अभविष्यतं, थसः तमादेशः। बहुवचने अभविष्यत, थस्य तादेशः। उत्तम पुरुषैकवचने मिपः हमादेशः, अभविष्य हम अतो गुणे इति पररूपम् अभविष्यम्। द्विवचने बहुवचने च वसः मसः सकारस्य लोपे अतो दीर्घो ययि इति अकारस्य दीर्घः, स तु दीर्घः। लृटि अपि भवति, अत्रापि भवति। तर्हि रूपं जातम् अभविष्याव अभविष्याम इति। एवं दृङ्गः अपि लकारस्य सर्वाणि रूपाणि साधितानि। अत्र अन्यत् विशिष्टं किमपि कार्यं नास्ति। सर्वाणि कार्याणि तु पूर्वतः एव उक्तानि सन्ति, तानि एव भवन्ति। केवलं विधायकं सूत्रम् अत्र आसीत्, तत् व्याख्यातम्। एवं च भूधातोः सर्वेषु दशसु लकारेषु सर्वाणि रूपाणि अस्माभिः साधितानि। अग्रिमः पाठः श्वः भविष्यति। अद्य अत्रैव विरामो विधातव्यः। ओम शान्तिः शान्तिः शान्तिः।